भानुगुप्तायातयानम् वेदमानीययो भुवि अध्यापयत्कण्वमुख्या तस्मै वेदात्मने नमः अभिवाद्य गुरुं सर्वाम् आदित्यादाचिदम्बरम् शुद्धशुक्लयजुःकान्व क्रमपाठप्रकाशरे उपैमि एमिकः कस्त्वा
తస్మై కర్మాణి కర్మాణి వాం వేషాయ వేషాయ వాం మాం ప్రత్యుష్టం ప్రత్యుష్టాం రక్షః ప్రత్యుష్టమిది ప్రతి పుష్టం రక్ష ప్రత్యుష్టా ప్రత్యుష్టారాజయ ప్రత్యుష్టా ఇది ప్రతి పుష్టా అరాజయో నిష్టత్వం నిష్టత్వాం రక్షాః నిష్టత్వమితి నిష్టత్వం రక్షో నిష్టత్వాః నిష్టత్వా అరాజయః నిష్టత్వా ఇది నిష్టత్వాః అరాజయో పూర్వం కరిక్షం అంతరిక్షమను అన్వేమి దూరసి అసి దూర్వ దూర్వ దూర్వంతం దూర్వంతం దూర్వ దూర్వతం తయ్యః యోస్మాన్ అస్మాన్ దూర్వతి దూర్వతి దూర్వ దూర్వతం తయ్యం యం వయం వయం దూర్వామః దూర్వామో దేవానాం దేవానామసి అసి సస్నీతమం సస్నీతమం వన్నీతమం సస్నీతమమిది సస్నీతమం వన్నీతమం పప్రీతమం వన్నీతమమిది వన్నీతమం పప్రీతమం జుష్టతమం పప్రీతమమిది పప్రీతమం జుష్టతమం దేవహూతమం జుష్టతమమిది జుష్టతమం దేవహూతమమహూతం దేవహూతమమిది దేవహూతమం అహ్రూతమసి అసి హవిర్ధానం హవిర్ధానం ద్రేణస్వ హవిర్ధానమితి హవి ధానం ద్రేణస్వ మాదేపతి యజ్ఞపతిపతి యజ్ఞపతి ఫాషీర్విష్ణో విష్ణుస్వ క్రమతాం గురు గురువాకాయ వాకాయాపహతం అపహతాం రక్షాః అపహతమిత్యపహతం రక్షో యక్షంతాం పంచ పంచ దేవస్య దేవస్య త్వా త్వా సవితుః సవితుః ప్రసవే ప్రసవేశ్వినోః ప్రసవైతి ప్రసవే అశ్వినోర్బాహుభ్యాం బాహుభ్యాం ఊష్ణః బాహుభ్యామితి బాహుభ్యాం ఊష్ణో హస్తాభ్యాం హస్తాభ్యామగ్నయే అగ్నయే జుష్టం జుష్టం గృహ్ణామి గృహ్ణామ్యగ్నిశోమాభ్యాం అగ్నిశోమాభ్యాం జుష్టం జుష్టం గృహ్ణామి గృహ్ణామి భూతాయ భూతాయ త్వా త్వానా నారాతయే అరాతయే స్వాహ స్వరభిక్షేషం అభివిక్షేషం దృహ్ణంతాం అభివిక్షేషమిత్యభి విక్షేషం దృహ్ణంతాం దుర్యాహ దుర్యా పృథివ్యాం పృథివ్యాము ఉర్వంతరిక్షం అంతరిక్షమను అన్వేమి ఏం పృథివ్యా పృథివ్యాస్వాభూ నాభూ సాధయామి సాధయామ్యదిత్యా అదిత్యా ఉపస్థే ఉపస్థేగ్నే ఉపస్థిత్యుపస్థే అగ్నే హవ్యం హవ్యాం రక్షస్వ రక్షస్వేతి రక్షస్వ పవిత్రే స్థ పవిత్రే ఇది పవిత్రే స్థో వైష్ణవ్యౌ వైష్ణవ్యౌ సవితు సవితుర్వాహ ప్రసవే ప్రసవత్ ప్రసవైతి ప్రసవే ఉత్పూర్ణామి మాం విచ్ఛిద్రేణ అచ్ఛిద్రేణ పవిత్రేణ పవిత్రేణ సూర్యస్య సూర్యస్య రశ్మిభిర్దేవీ రశ్మిభిర్ రశ్మి
भी देवी रावा आवो अग्रे गुवा अग्रे गुवो अग्रे गुवा अग्रे गुवाइत्य अग्रे गुवा अग्रे गुवो अग्रे अग्रे गुवाइत्य अग्रे गुवा अग्रे इमं इमाद्या अद्य यज्ञं यज्ञं नायता नायता सुधातुं सुधातुं यज्ञपरतिं सुधातुमिति सुधातुं यज्ञपरतिं देवायुवं यज्ञपरतिमिति यज्ञपरतिं देवायुमयि युष्माः देवयुवमिति देवायुवं युष्मा इन्द्राः इन्द्रो वृणीता वृणीतवृत्रतोर्ये वृत्रतोर्ये यूयम् वृत्रतोर्यैति वृत्रतोर्ये यूयमिन्द्रम् इन्द्रावृणीद्धम् अवृणीद्धम् वृत्रतोर्ये वृत्रतोर्ये प्रोक्षिताः वृत्रतोर्यैति वृत्रतोर्ये प्रोक्षितास्था प्रोक्षिता इति प्रमुक्षिताः स्थाग्नये अग्नये यत्त्वा वाजिष्टम् जिष्टम् प्रा प्रोक्षामि मुक्षाम्यग्निशोमाभ्याम् अग्निशोमाभ्याम् त्वा वाजिष्टम् जिष्टम् प्रा प्रोक्षामि मुक्षामि दीव्याय दीव्याय कर्मणे कर्मणे सुन्दद्धम् सुन्दद्धम् देवयज्ञायी देवयज्ञायीयते देवयज्ञाया इति देव यज्ञायी यद्वाः गोशुद्धः अशुद्धः पराजगान पराजगानैतते पराजगानैति पराजगान ये तद्वाः वस्तते तच्छुन्धामि शुन्धामीति शुन्धामि शर्मा आसि अस्य वरधूतम् अवधूताम् रक्षाः अवधूतमित्यवधूतम् रक्षोऽवधूताः अवधूता अरातयः अवधूता इत्यवधूताः अरातयो दित्याः अदित्यास्त्वके पगसि असि प्रति प्रतित्वा त्वादीतिः अदीतिर्वेत्तु वे त्वद्रीः अद्रीरसि असि वानस्पत्यः वानस्पत्यो ग्रावाः ग्रावासि असि पृथुबुध्नः पृथुबुध्नः प्रति पृथुबुध्न इति पृथुबुध्नः प्रतित्वा त्वादित्याः अदित्यास्त्वके त्वग्वेत्तु ते त्वग्नेः अग्नेस्तनोः तनुरसि असि वाचः वाचो विसर्जनम् विसर्जनम् देववीतये विसर्जनमिति विसर्जनम् देववीतये त्वा देववीतय इति देववीतये त्वा गृह्णामि गृह्णामि गृहन् गृहन् ग्रावाः ग्रावासि असि वानस्पत्यः वानस्पत्यः सः स इदम् इदम् देवेभ्यः देवेभ्यो हव्यम् हव्याम् शनेष्व शनेष्व सुशमी शमिष्वेति शमिष्व सुशमी शमेष्व सुशमीति सुशमी शमेष्व हविष्कृते शमिष्वेति शमिष्व हविष्कृतेः हविष्कृतिति हवीः कृते येहि इहि कुक्कुटः कुक्कुटोऽसि असि मधुजिह्वः मधुजिह्व इषम् मधुजिह्व इति मधु जिह्वः इषमोर्जम् ओर्जमावद आवद वद वयम् वयाम् सङ्घाते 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 येष्मा सङ्घाते सङ्घात इति सङ्घाते सङ्घाते ज्येष्मवर्षवृद्धम् वर्षवृद्धमसि वर्षवृद्धमिति वर्षवृद्धम् असि प्रति प्रतित्वा त्वा वर्षवृद्धम् वर्षवृद्धम् वेत्तु वर्षवृद्धमिति वर्ष
युद्धम् वेत्तु पराभूतम् पराभूताम् रक्षाः पराभूतमिति पराः भूतम् रक्ष प्रतीभूताः प्रतीभूताहरादयः प्रतीभूता इति प्रतीभूताः अनातयोपहतम् अपहताम् रक्षाः अपहतमित्यपहतम् रक्षो वायुः वायुर्वाः गोवी विवीनक्तु विनक्तु देवः देवो वाः अस्सविता सविता प्रति गृह्णातु गृह्णातु हिरण्यपाणिः हिरण्यपाणिरच्छिद्रेण हिरण्यपाणिभिः हिरण्यपाणिः अच्छिद्रेण पाणिनाः पाणिनेति पाणिनाः दृष्टीरसि अस्य अपाग्ने अग्ने अग्निम् अग्निमामादम् आमादम् जहि आमादमित्याम अदम् जहिनिः निष्क्रव्यादम् क्रव्यादाहम् सेधा क्रव्यादमिति क्रव्या अदम् सेधादे वयदम् आदे वयदम् देवयजम् वः देवयजमिति देव इदम् वहध्रुवम् ध्रुवमसि असि पृथिवीम् पृथिवीन्द्रेगृह ब्रह्मबलि ब्रह्मबलित्वा ब्रह्मबलीति ब्रह्मबलि त्वा क्षत्रवलि क्षत्रवलि सजातवलि क्षत्रवलीति क्षत्रबलि सजातवन्युवा सजातवनीति सजातबलि उपदधावि दधावि द्विषतः द्विषतोपधाय अधायाग्ने अग्ने ब्रह्मा ब्रह्मीष्व ऋग्णीष्वधर्मम् धर्मसि अस्यन्तरिक्षम् अन्तरिक्षम् द्रेह द्रेन्वधर्त्रम् धर्त्रम् दिवम् दिवम् विश्वाभ्यः विश्वाभ्यस्त्वा आशाभ्यः आशाभ्य उप उपदधामि दधामि द्विषतः द्विषतो दधाय दधाय चिताः चितस्था स्थोध्वचिताः वोध्वचितो भृगूणाम् वोध्वचित इत्योध्वचिताः भृगूणामङ्गीरसाम् अङ्गीरसाम् तपसा तपसा तप्यध्वम् तप्यध्वमिति तप्यध्वम् दिशासि असि परम्पती पर्वती प्रति प्रतित्वा त्वादित्याः अदित्यास्त्वदे त्वद्वेत्तु वेत्तु दिवः दिवस्कम्भनि स्कम्भन्यसि असि धिषणाः धिषणासि असि पार्वतेयी पार्वतेयी प्रति प्रतित्वा त्वा पर्वती पर्वती वेत्तु वेत्तु धान्यम् धान्यासि असि धिनुहि धिनुहि देवाय देवान् धिनुहि धिनुहि यज्ञम् यज्ञम् धिनुहि धिनुहि यज्ञपातिम् यज्ञपातिम् धिनुहि यज्ञपातिमिति यज्ञपातिम् धिनुहि माम् मायि यज्ञम् यज्ञम् प्राणाय यज्ञम्यमिति यज्ञम् प्राणाय त्वा स्वदानाय उदानायम् यानाय उदानायेत्युत् आनाय यानाय दीर्घाम् यानायेति आनाय दीर्घाम् अनुप्रसीतिम् प्रसीतिमायुषे प्रसीतिमिति प्रसीतिम् आयुषे धाम् धाम् चक्षुषे चक्षुषे त्वा त्वा महीनाम् महीनाम् पयाः पयोऽसि असि वेदः वेदोऽसि असि वेद वेदयेन येन त्वम् त्वम् देव देव वेद वेददेवेभ्यः देवेभ्यो वेदः वेदो भवः अभवस्तेन तेन मह्यम् मह्यम् वेदः वेदो भव भवेति भव
संवरपामि वपामिसं समापाह आपोषधीभिः ओषधीभिः सं समोषधयः ओषधयो रसेन रसेन सं सां रेवतीः रेवतीभ्यगदीभिः जगदीभिः सं मधुमतीः मधुमतीयम् मधुमतीभिः मधुमतीरिति मधुमतीः मधुमतीभिपृच्छन्ताम् मधुमतीभिरिति मधुमतीभिः पृच्छन्ताम् जनयत्ये जनयत्ये त्वासम् संयौमि यौमीदम् इदमग्नेः अग्नेरिदम् इदमग्नीशोमयोः अग्निशोमयो ऋषे ऋषे त्वा त्वा धर्मः धर्मोऽसि असि विश्वायुः विश्वायोरुप्रथाः विश्वायुरिति विश्व आयुः गुरुप्रथाः गुरुप्रथा इत्युरुप्रथाः गुरुप्रथस्व रथस्वोरु गुरुते ते यज्ञपतिः यज्ञपतिः पृथताम् यज्ञपतिरिति यज्ञपतिः पृथताग्निः अग्निष्टे ते त्वजम् त्वजम् माहींसीत् हींसीदन्तरीतम् अन्तरीताम् रक्षाः अन्तरीतमित्यन्तः एतम् रक्षोऽन्तरीताः अन्तरीतारातयः अन्तरीता इत्यन्तः ईताः अरातयो देवः देवस्ताः त्वा सविता सविता श्रापयतु श्रापयतु वरिष्ठे वरिष्ठे धि अधिनागे नागे माभेः भेर्मा मा सं संविद्धाः वृद्धा अतमेरुः अतमेरुर्यज्ञः यज्ञोतमेरुः अतमेरुर्यजमानस्य यजमानस्य प्रजा प्रजा भूयात् प्रजेति प्राजा भूयात्त्रिताय त्रिताय द्विताय द्वितायैकताय एकताय त्वा चेदित्वा आदले नदेद्धरकतम् अद्धरकतम् देवेभ्यः अद्धरकतमित्यद्धरकृतम् देवेभ्यन्द्रस्य इन्द्रस्य बाहुः बाहुरसि असि दक्षिणः दक्षिणः सहस्रभृष्टिः सहस्रभृष्टिः शततेजाः सहस्रभृष्टिरिति सहस्रभृष्टिः शततेजा वायुः शततेजा इति शततेजाः वायुरसि असि तिग्मतेजाः तिग्मतेजाद्विषतः तिग्मतेजा इति तिग्मतेजाः द्विषतो वधः वध पृथिव्यै पृथिव्यै ब्रह्मा ब्रह्मासि असि पृथिवी पृथिवीदेवयजनि देवयजन्योषध्याः देवयजनीति देव यजनि ओषध्यास्ते ते मूलम् मूलम् माहींसिषम् हींसिषम् व्रजम् व्रजम् गच्छ गच्छ गोष्ठाम् गोष्ठानम् वर्षतु गोस्थानमिति गोस्थानम् वर्षतु ते ते द्यौः द्यौर्वधानः प्रधानदेव देवसवितः सवितः परमस्याम् सवितरिति सवितः परमस्याम् पृथिव्याम् पृथिव्याग्नेशतेन शतेन पासीः पासीर्यः योऽस्मान् अस्मान् वेष्टि वेष्टियम् यम् च वयम् वयम् युष्मः युष्मस्तम् तमताः अतो मामौके मौगप अपारम् परम् लज्जासम् लज्जासम् पृथिव्यै पृथिव्यै देवयजनात् देवयजनादरारो देवयजनादिति देव यजनात् अररो दिवम्
अरयोजित्यररो दिवं मा पप्रः पप्तो दक्षः दक्षस्ते तेद्याम् द्याम् मास्कम् स्कङ्गायत्रेण गायत्रेण त्वा पाच्छन्दसा छन्दसा परिगृह्णामि गृह्णामि त्रयेष्टोभेन त्रयेष्टोभेन जागरतेन त्रयेष्टोभेनेति त्रयेष्टोभेन जागरतेन त्वा पाच्छन्दसा छन्दसा परिगृह्णामि गृह्णामि सूक्ष्मा सूक्ष्मा चासि असि शिवा शिवा चासि असि सोना सोना चासि असि सुषदाः सुषदाः च सुषदेति सुषदा चासि अस्योर्जस्वती ऊर्जस्वती च चासि असि पयस्वती पयस्वती च चेति च पुरा पूर्वस्य पूर्वस्य विसृपाः विसृपो विरप्सिन् विसृप इति विसृपाः विरप्सिन् उदागाय विरप्सिन्निति विरप्सिन् उदागाय पृथिवीम् उदादायेत्युत् आदाय पृथिवीम् जीवदाहामि जीवदाहामिति जीवदाहाम् यामैरायन् ऐरायज्ञश्चन्द्रमासि चन्द्रमासि स्वधाभिः स्वधाभिस्ताम् ताम् धीरासः धीरा आसो अनुदिश्य अनुदिश्य यजन्ते अनुदिश्येत्यनुदिश्य यजन्त इति यजन्ते द्विषलो वदः मधोऽसि असीत्यसि अनीशितोऽसि अनीशित इत्यनीशितः असि सपत्नक्षित् सपत्नक्षिद्वाजिनम् सपत्नक्षिदिति सपत्नक्षिदे वाजिनम् त्वाजेऽध्यायैः वाजेऽध्यायीसम् वाजेऽध्याया इति वाच विध्यायैः सम्माज्ञि माज्ञनीशिता अनीशितासि अनीशितेत्यनीशिता असि सपत्नक्षिते सपत्नक्षिद्वाजिनी सपत्नक्षिदिति सपत्नाक्षिद् वाजिनीम् त्वाजेऽध्यायी पाजेऽध्यायीसम् पाजेऽध्याया इति वाच विध्यायी सम्मार्ज्ञि माज्ञदित्यै अदित्यैरास्मासि असीन्द्राण्यै इन्द्राण्यै सम्महानम् सम्महानम् विष्णोः सम्महानमिति सम् महानम् विष्णोर्वेष्पः वेष्पोऽसि अस्योद्ये ऊर्ध्ये त्वा त्वादध्येन तदध्येन त्वा चक्षुषा चक्षुषा वा अवापश्यामि पश्याम्यग्ने अग्नेर्जिह्वा जिह्वासि असि सुभूः सुभूर्देवेभ्यः सुभूरिति सुभूः देवेभ्यो धाम्ने भव धाम्ने भव यजुषे सवितुः यजुषे यजुष इति यजुषे सवितुस्त्वाः त्वा सवितुः सवितुर्वाः वस्तेजाः तेजोऽसि असि शुक्रम् शुक्रममृतम् अमृतम् धाम धाम नाम नामासि असि प्रियम् प्रियम् देवानाम् देवानामनाधिष्टम् अनाधिष्टम् देवयजनम् देवयजनीयः देवयजनमिति देव यजनम् यस्ते ते प्राणः प्राणपशुषु पशुषु प्रविष्टः प्रविष्टो देवानाम्
विष्टैति प्र विष्टः देवानाम् निष्ठाम् निष्ठामनु विष्ठान्ति स्थाम् अनुयः योगीतस्थे वितस्थमात्मन्वान् वितस्थ इति वितस्थे आत्मन्वान् सो न आत्मन्वानित्यात्मन् वान् सोमघृतवान् घृतवान् हि घृतवानिति घृत वान् हि भूत्वा भूत्वाग्निम् अग्निम् गच्छ गच्छ स्वाहा स्वर्यजमानाय यजमानाय निन्दा इन्देति निन्दा ओ आघरे स्थः अग्नये त्वा त्वादुष्टम् दुष्टम् रोक्षामि रोक्षामि वेदीः वेदीरसि असि बलिभिषे बलिभिषे त्वा त्वादुष्टाम् दुष्टाम् रोक्षामि रोक्षामि बलिभिः बलिभिरसि असि शृभ्रः सृग्रस्त्वा सृग्वयिति सृगेभ्यः प्रादुष्टम् दुष्टम् प्रा रोक्षामि रोक्षाम्यदित्ये अदित्ये व्युन्दानम् व्युन्दानमसि व्युन्दानमिति विन्दानम् असि विष्णोः विष्णोः स्तुपः स्तुपोऽसि अस्योऽन्नम् रदसम् भोवर्णम् रदसम् त्वा ओवर्णम् मृदसमित्योवर्ण मृदसम् त्वास्तृणामि स्तृणामि श्वासस्थाम् श्वासस्थाम् देवेभ्यः श्वासस्थामिति सुवासस्थाम् देवेभ्यो भूपातये भूपातये स्वाहा भूपातय इति भूपातये स्वाहा भुवनपतये भुवनपतये भूतानाम् भुवानपतये इति भुवानपतये भूतानां पतये पतये स्वाहा स्वाहा गन्धर्वः गन्धर्वस्वाहा विश्वावसुः विश्वावसुः परि विश्ववसुरिति विश्ववसुः परि दधातु दधातु विश्वस्य विश्वस्यारिष्टि परिति यजमानस्य यजमानस्य परिधिः परिधिरसि परिधिरिति परिधिः अस्यग्निः अग्निलः इलैलिलः ईलितमिन्द्रस्य इन्द्रस्य बाहुः बाहुरसि असि दक्षिणः दक्षिणो मित्रावरुणौ मित्रावरुणौ त्वा कोत्तरतः उत्तरतः परि परिधत्ता धत्ताम् ध्रुवेण ध्रुवेण धर्मेण धर्मणेति धर्मेण वीतिहोत्रम् वा वीतिहोत्रमिति वीतिहोत्रम् त्वा कवे कवे द्युमन्तम् द्युमन्तांसम् द्युमन्तमिति द्युमन्तम् समी धीमहि धीमहीति धीमहि अग्नेः बृहन्तम् बृहन्तामध्वरे अध्वर इत्यध्वरे समिदसि समिदिति सम् इति असि सूर्याः सूर्यस्त्वा त्वा पुरस्तापि पुरस्तात्पातु पातु कस्याः कस्याश्चिते चिदभिषस्त्यै अभिषस्त्यै सवितुः अभिषस्त्या इत्यभिषस्त्यै सवितुर्बाहु बाहुस्थाः बाहु इति बाहु स्थ ओर्णम् मदसम् ओर्णम् मदसम् त्वा ओर्णम् मृदसमित्योर्ण मृदसम् त्वा स्तृणामि स्तृणामि श्वासस्थम् श्वासस्थम् देवेभ्यः श्वासस्थमिति सु आसस्थम् देवेभ्य आत्वा आत्वा त्वावसावः वसवो रुद्राः रुद्राः
सन्तु सन्तु पिताची पिताच्यसी असि जुहुः जुहुवन्नाम नामसा सेदम् इदम् प्रियेण प्रियेण धाम्ना धाम्ना प्रिये प्रिये सदसि सदसि सीता शीतोपभृते उपभृध्रुवा उपभृत्युप भृते ध्रुवा प्रियेण प्रियेण धाम्ना धाम्ना प्रिये प्रिये सदसि सदसि सीता शीतध्रुवा ध्रुवा सदन् असदन् ऋतस्य योनौ योनौ ता विष्णो विष्णो पाहि विष्णो इति विष्णो पाहि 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 यज्ञम् यज्ञम् पाहि पाहि यज्ञपतिम् यज्ञपतिम् पाहि यज्ञपतिमिति यज्ञपतिम् पाहि माम् पाहि यज्ञम् यज्ञमिति यज्ञज्ञम् अग्ने वाजयते वाजयिद्वाजम् वाजयिति वाजयते वाजम् वासरिष्यन्तम् सरिष्यन्तम् वाजचितम् वाजचिताम् सम् वाजचितमिति वाजकृतम् सम्मार्जिनि मार्जिनमाः नमो देवेभ्यः देवेभ्यः स्वधा स्वधा पितृभ्यः पितृभ्यः श्रियमे पितृभ्य इति पितृभ्यः श्रियमे मे श्रियमे इति सुयमे मे भूयास्तम् भूयास्तमस्कन्नम् अस्कन्नमद्य अद्याज्यम् आज्यम् देवेभ्यः देवेभ्यः सम् सम्भीयासम् भियासमङ्घ्रीणा अङ्घ्रीणा विष्णो विष्णो मा विष्णो इति विष्णो मा त्वा अवक्रमिषम् क्रमिषम् वसुमतीम् वसुमतीमग्ने वसुमतीमिति वसुमतीम् अग्ने ते ते छायाम् छायामुप उपस्थेयम् स्थेयम् विष्णोः विष्णोस्थानम् स्थानमसि असीतः इत इन्द्राः इन्द्रो वीर्यम् वीर्यमकृणोत् ोद्धरः अध्वर आस्थादे आस्थादे अस्थादग्ने अग्ने वेः वेर्होत्रम् होत्रम् वेः वेद्योत्यम् ज्योत्यमवताम् अवताम् त्वाद्यावापृथिवी द्यावापृथिवी अव द्यावापृथिवी इति द्यावापृथिवी अवत्वम् त्वम् द्यावापृथिवी द्यावापृथिवी सृष्टकृते द्यावापृथिवी इति द्यावापृथिवी सृष्टकृद्देवेभ्यः सृष्टकृतिसृष्टकृते देवेभ्य इन्द्राः इन्द्राज्येन आज्येन हविषाः विषा भूत् भूत् स्वाहा स्वाहा सन् सन् ज्योतिषा ज्योतिषा ज्योतिः ज्योतिरत्र अत्र पितरः पितरो मानयध्वम् मानयध्वम् यथा भागम् यथा भागमादेशायध्वम् यथा भागमिति यथा भागम् आदेशायध्वम् वृषायध्वमीमदन्त ऋषयुद्धमिति ऋषयुद्धम् अमीमदन्तपितराः पितरोः यथा भागम् यथा भागमावेशायिषत यथा भागमिति यथा भागम् आवेशायिषत अवेशायिषतोपाभूता उपाभूता पृथिवी उपाभूते उपभूता पृथिवी माता मातोपा उपमाम् पृथिवी पृथिवी माता माता स्वायता स्वयता अग्निः अग्निराग्निध्वात् आग्निध्वात् स्वाहा स्व
स्वाहोपहूता उपाहूतो द्यौः उपाहूत इत्युप हूता द्योष्पिता पितोप उपमाम् माम् द्यौः द्योष्पिता पिता प्रयताम् प्रयतामग्निः अग्निराग्निद्रात् आग्निद्रात् स्वाहा स्वाहा मयि मयीदम् इदमिन्द्राः इन्द्र इन्द्रियम् इन्द्रियम् दधातु दधात्तस्मान् अस्मान् राजाः रायो मघवानः मघवान् सचन्तान् मघवानमिति मघवानः सचन्तामस्माकम् अस्माकम् सन्तु सन्ताशिषाः आशिषः सत्याः आशिषयित्या शिषाः सत्यानाः न सन्तु सन्ताशिषाः आशिषोऽग्नेः आशिषयित्या शिषाः अग्नेः वाजजित् वाजजिद्वाजम् वाजयिति वाजयित् वाजम् त्वा सश्रवाग्नेशम् सश्रवाग्नेशम् वाजजितम् सश्रवाग्नेशमिति सश्रवाग्नेशम् वाजजितांसम् वाजजितमिति वाजजितम् संवार्ज्मी वार्ज्मीति वार्ज्मी देव सवितः सवित एतम् एतम् त्वा त्वा वृणते वृणते बृहस्पतिम् बृहस्पतिम् ब्रह्मान् ब्रह्मानम् तत् तदहम् अहम् मनसे मनसे त्वा प्रब्रवीमि ब्रवीमि मनाः मनो गायत्री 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 त्रिष्टुभे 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 त्रिष्टुभयति त्रिस्तुभे त्रिष्टुजगत्ति त्रिस्तुभिति त्रिस्तुभ जगत्ति जगति जगत्यनुष्टुभे अनुष्टुभे नुष्टुभ अनुस्तुभयित्यानुस्तुभे अनुष्टप्रजापातये अनुस्तुभित्यानुस्तुभ प्रजापातये प्रजापातिः प्रजापातय इति प्रजापातये प्रजापातिर्विश्वेभ्यः प्रजापातिरिति प्रजापातिः विश्वेभ्यो देवेभ्यः देवेभ्यो बृहस्पतिः बृहस्पतिर्देवानाम् देवानाम् ब्रह्मा ब्रह्माहम् अहम् मनुष्याणाम् मनुष्याणाम् भूः भूवद्भुवाः भुवः स्वाहा स्वन्निरस्तः निरस्तः पाप्मा निरस्त इति निः अस्तः पाप्मेदम् इदमहम् अहम् बृहस्पतेः बृहस्पतेः सदसि सदसि सीदामि सीदामि मित्रस्य मित्रस्य त्वा त्वा चक्षुषा चक्षुषा प्रति प्रतीक्षे ईक्षे प्रति प्रति गृह्णामि गृह्णाम्यादरे आदरे तदेग्ने अग्ने स्वाहा त्वास्येन आस्येन प्रास्नामि अस्नामि बृहस्पतेः बृहस्पतेर्मुखेन मुखेन याः या अप्सु अप्सुन्तः अप्सिकृत्सु अन्तर्देवताः देवतास्ताः ता इदम् इदाम् समयन्तु समयन्तु स्वाहाकृतम् स्वाहाकृतम् यथम् स्वाहाकृतमिति स्वाहा कृतम् जठरमिन्द्रस्य इन्द्रस्य गच्छ गच्छ शशिला शशिला मे मे मा सम्पृक्थाः पृक्था ऊर्ध्वम् ऊर्ध्वम् मे मे नाभेः नाभेः सीला
शरीरेन्द्रस्य इन्द्रस्य त्वा जठरे जठरे साधयामि साधयामि प्रजापतेः प्रजापतेर्भागः प्रजापतेरिति प्रजापतेः बाहोऽसि अस्योर्जस्वान् ओर्जस्वान् पयस्वान् पयस्वान् प्राणापानौ प्राणापानौ मे मे पाहि पाहि समानौ यानौ समानौ याना उदानौ यानौ उदानौ याना ऊर्ग ऊर्गसि अस्योर्जम् ओर्जं मयि मयि धेहि धेह्यक्षीतिः अक्षीतिरसि असि मा मा मे मे क्षेष्ठाः क्षेष्ठा अमुत्र अमुत्रामुष्मिन् अमुष्मिन् लोके लोक इह इह च चेति च एषा ते ते अग्ने अग्ने समित् समित्रया समिति समित् तया बद्धस्व बद्धस्व च आच च प्यायस्व प्यायस्वेति प्यायस्व वर्धिषि महि च वयम् वयमाच आच च प्यासिषि महि प्यासिषि महीति प्यासिषि महि एतत्ते ते देव देवसवितः सवितर्यज्ञम् यज्ञम् प्राहुः आहुर्बृहस्पतये बृहस्पतये ब्रह्मणे ब्रह्मणे तेन तेन यज्ञम् यज्ञमावावलेन तेन यज्ञपातिम् यज्ञपातिम् तेन यज्ञपातिमिति यज्ञपातिम् तेन मामाव अवमनाः मनोज्योतिः ज्योतिर्जुषता जुषतामाज्यस्य आज्यस्य बृहस्पतिः बृहस्पतिर्यज्ञम् यज्ञमिमम् इमम् रामोतु तनोत्वरिष्टम् अरिष्टम् यज्ञम् यज्ञांसम् समिमम् इमम् दधातु दधातु विश्वे विश्वे देवासाः देवास इह इह मादयन्ता मादयन्तामो ॐ प्रा प्रतिष्ठा तिष्ठेति तिष्ठा अग्निशोमयोरुज्जीतिम् उज्जीति मनो उज्जीति विद्युत् जीतिम् अनूत् उज्जेहम् देहम् वाजस्य वाजस्य मा रसवेन रसवेन प्रा रसवेनेति प्रसवेन रोहामि ऊहाम्यग्निशोमौ अग्निशोमौतम् तमप अपानुदतायः योऽस्मान् अस्मान् वेष्टि देष्टियम् यम् च वयम् वयम् दुष्मः दुष्मो वाजस्य वाजस्येनम् एनम् रसवेन रसवेनाप रसवेनेति प्रसवेन अपो ओहामि ओहामीन्द्राज्ञोः इन्द्राज्ञोरिन्द्राग्नी इन्द्राग्नी वसुभ्यः इन्द्राग्नी इति इन्द्राग्नी वसुभ्यस्त्वा वसुभ्यैति वसुभ्यः वा रुद्रेभ्यः रुद्रेभ्य आदित्येभ्यः आदित्येभ्यः सम् सञ्जानाथाम् जानाथाम् जावापृथिवी जावापृथिवी मित्रावरुणौ जावापृथिवी इति जावापृथिवी मित्रावरुणौ कृत्वा काविष्ट्या वृष्ट्यावताम् अवताम् यन्तु यन्तु वयाः वयो रिक्तः रिक्तोरिगाणाः रिगाणामरुताम् मरुताम् वृषतीम् वृषतीम् गच्छ गच्छ वसा
असा प्रश्नी प्रश्नत भूत्वा भूत्वा दिवं दिवं गच्छ गच्छ ततः ततो नः नो वृष्टिं वृष्टिमावाह आवाह वह चक्षुष्पाः चक्षुष्पासि चक्षुष्पा इति चक्षुः पाः असि चक्षुः चक्षुर्मन् मे मे पाहि पाहि यं परिधिं परिधिं पर्यदत्थाः परिधिमिति परिधिं पर्यदत्था अग्नेः पर्यदत्थानिति परि अदत्थाः अग्नेः देव देवपणिभिः पणिभिर्गुह्यमानः पणिभिर्दि पणिभिः गुह्यमानस्तम् तन्ते तयेतम् एतमनु अनुजोषम् जोषम् भरामि भराम् एषः एष न नेत् इत्वत् तदपचेतया आतै अपचेतया आता अग्नेः अवचेतया आता इत्यापचेतया आतै अग्नेः प्रियम् प्रियम् पाथाः पाथोऽपि अपीतम् इदाम् सर्गस्रवभागाः सर्गस्रवभागास्था सर्गस्रवभागा इति सर्गस्रवभागाः स्थेषा इषा बृहन्ताः बृहन्तः प्रस्तरेष्ठाः प्रस्तरेष्ठाः पारिधयाः प्रस्तरेष्ठा इति प्रस्तरे स्थाः परिधयश्च परिधय इति परिधयाः च देवाः देवा इमाम् इमाम् वाचम् वाचामभि अभिविश्वे विश्वे गृणन्ताः गृणन्ता आसत्य आसत्यास्मिन् आसत्येत्या सद्य अस्मिन् वर्गिषि वर्गिषि मादयध्वम् मादयद्वर्गस्वाहा स्वाहा वाट् वाट् घृताची घृताचीयस्थः घृताची इति घृताची स्थो दुर्यौ दुर्यौ पातम् पाताम् सुम्ने सुम्ने स्थाः सुम्ने इति सुम्ने स्थस्सुम्ने सुम्ने मा दत्तम् धत्तमिति दत्तम् अग्ने दग्धायो अदग्धायोऽसीतमा अदग्धायो इत्यदग्ध आयो असीतम पाहि पाहि मा दित्यो दित्यो पाहि पाहि प्रसित्यै प्रसित्यै दुरिष्ट्यै प्रसित्या इति प्रसित्यै दुरिष्ट्यै दुरद्मन्यै दुरिष्ट्या इति दुः इष्ट्यै दुरद्मन्या अविषम् दुरद्मन्या इति दुः अद्मन्यै अविषम् नाः न पितुम् पितुम् कृणु कृणु सुषदा सुषदायो नौ सुसरेति सुसदाः यो नौ स्वाहा स्वाहा वाट् वालग्नये अग्नये संवेशपातये संवेशपातये स्वाहा संवेशपातये इति संवेशपातये स्वाहा सरस्वती सरस्वती यशो भगिन्यै यशो भगिन्यै स्वाहा यशो भगिन्यामिति यशः भगिन्यै स्वाहो लोकाले उलोकाले मुसाले मुसाले यत् यच्च च सोऽर्पे सोऽर्प आशिश्लेष आशिश्लेष द्विषदि आशिश्लेषेत्या शिश्लेष द्विषदि यत् यत्कपाले कपाल उत्पृषाः उत्पृषो विपृषाः उत्पृष इत्युत् पृषाः विपृषस्सं विपृष इति विपृषाः सञ्जुहोमि युहोमि सत्याः सत्याः सन्तु सन्तु यजमानस्य यजमानस्य कामाः कामाः स्वाहा स्वाहाप्यायताम् आप्य
व्यायताम् व्यायताम् ध्रुवा ध्रुवा हविषाः हविषाः घृतेन घृतेन यज्ञीयज्ञम् यज्ञीयज्ञम् प्रति यज्ञीयज्ञमिति यज्ञम् यज्ञम् प्रति देवयद्भ्याः देवयद्भ्यः सूर्यायाः देवयद्भ्यैति देवयत् भ्याः सूर्याया ऊधाः ऊधो अदित्याः अदित्या उपस्थे उपस्थ उरुधारा उपस्थैत्युप स्थे उरुधारा पृथिवी उरुधारेत्युरु धारा पृथिवी यज्ञे यज्ञे अस्मिन् अस्मिन्नित्यस्मिन् देवाः गातुविदः गातुविदो गातुम् गातुविदैति गातुविदः गातुमित्त्वा इत्त्वा गातुम् गातुमीता इतेति ईता मनसस्पते पत इमम् इमम् देव देवयज्ञम् यज्ञग्रस्वाहा स्वाहा वाते वाते घृतेन घृतेन समादित्यैः आदित्यैर्वसुभिः वसुभिः सम् वसुभिरिति वसुभिः सं मरुद्भिः मरुद्भिः सम् मरुद्भिरिति मरुद्भिः समिन्द्राः इन्द्रो विश्वदेवेभिः विश्वदेवेभिरन्ताम् विश्वदेवेभिरिति विश्व देवेभिः दिव्यम् दिव्यम् नभाः नभो गच्छतु गच्छतु यत् यत् स्वाहा स्वाहा कः स्वाहा वावी विमुञ्चति मुञ्चति सः स कस्मै कस्मै तस्मै तस्मै पोषाय पोषाय रक्षसाम् रक्षसाम् भागः भागोऽसि असि वेषः वेषोऽसि अस्युपवेशः उपवेशोद्विषतः उपवेश इत्युपवेशः विषतो ग्रीवाः ग्रीवा उप उपावे विद्धि वे विद्धि वेषान् वेषाम् अग्ने अग्ने सुभगा सुभगधारय सुभगेति सुभगा धार एका इकर्धाः वृद्धात्कर्मण्याः कर्मण्या अनापायिनः अनापायिनो यथा अनापायिन इत्यनापायिनः यथा सन् असन् जुहोमि जुहोमि त्वा ता सुभगा सुभगसौभगाय सुभगेति सुभगा सौभगाय पुरुतमम् पुरुतमम् पुरुहूता पुरुतममिति पुरुतमम् पुरुहूतश्रवस्यन् पुरुहूतेति पुरुहूत श्रवस्यन्निति श्रवस्यन् संवच्चसा वच्चसा वयसा वयसा सं सन्तनोभिः तनोभिरगम् महि अगम् महि मनसा मनसा सं सां शिवेन शिवेनेति शिवेन त्वष्टाः सुदत्राः सुदत्रो वि सुदत्र इति सुदत्राः विदधातु दधातुरायाः रायो नो अनु माष्टु माष्टु तन्वाः तन्वो यत् यद्विलिष्टम् विलिष्टमिति विलिष्टम् यज्ञसं सञ्च चे त उप उप च शिवे शिवे मे मे सं सन्तिष्ठस्व तिष्ठस्वारिष्टे अरिष्टे स्विष्टे स्विष्टे मे स्विष्ट इति सु इष्टे मे सं सन्तिष्ठस्व तिष्ठस्त दिवि दिवि विष्णोः विष्णुर्वि व्यक्रग्रस्त अग्रग्रस्त जागरतेन जागरतेन छन्दसा छन्दसा ततः ततो निर्भक्तः
nidvakto yaha nidvakta yitinihi nvaktaha yosmane asman veshti veshtiyam yancha charvayam vayam dishmaha yushmantarikshe antarikshe trishtubhena trishtubhena pruthivyam trishtubhena trishtubhena pruthivyam gayatrena gayatrena asmat asmadanna ape annadasi asse pravittaya aha pratishthaya aganna pratishthaya iti prati sthaya aha aganma swaha swasam swarija swaha sanjodisha jodisha bhuma abhuma svayam bhuh svayam bhurasi svayam bhuriti svayam bhuh asi sreshtaha sreshto rasmihi rasmir vachodaha vachodasi vachoda iti vachaha daha asi vachaha vacho me vedehi dehi suvaryasya suvaryasya vritam avritamanu avritamitya vritam anva vartte avartte vartte agne agne grihavate grihavate sugrihapati grihapata iti grihapate sugrihapati raham sugrihapati riti su grihapatihi aham tvaya tvaya grihapatya grihapatya bhujasam grihapatyeti grihapatya bhujasam sugrihapatihi sugrihapatistvam sugrihapati riti su grihapatihi tvam maya maya grihapatya grihapatya bhujah grihapatyeti grihapatya bhuya asthuri asthurinaha no garhavatyani garhavatyani santu garhavatyani ti garhavatyani santu satam satam himaha himas tigmena tigmena naha nastejasa tejasa sam sam sishadhi sishadhi suvaryasya suvaryasya vratam avratamanu avratamitya vratam anvavarte avarte vartaiti varte guru vishnu krishnavi krishna iti vishnu vikramasva ramasvoru urukshaya aya kshaya ayanaha naskridhi kridhi iti kridhi asyanu anuma matanuhi tanukyasmin asmin yajne yajnesyam asyagya sadhukrityayam sadhukrityayam asmin sadhukrityayam iti sadhukrityayam asmin anne asmin asmin loke loka idam idam me तन्मेदं इदं वीर्यं वीर्यं पुत्रः पुत्रो अनुसन्तानोतु अनुसन्तानोत्तग्ने अनुसन्तानोत्तित्यनु सन्तानोतु अग्ने औव्रतपते व्रतपते व्रतं व्रतपत इति व्रतपते व्रतमाचारिषम् अचारिषं तत् तदशकम् असकं तत् तन्मे अराधीदम् इदमहम् अहय्यः यदेव एवास्मि अस्मि सः स एव एवास्मि अस्मीत्यस्मि अग्नये गव्यवाहनाय गव्यवाहनाय स्वाहा
वाहनायेति कव्य वाहनाय स्वाहा सोमाय सोमाय पितृमते स्वाहा पितृमत इति पितृमते परिश्रुतमिति परिश्रुतम् सुरास्त स्तत्पर्यात तत्पर्यातमे मे पितृन् पितृनिति पितृन् ॐ समिहाग्निम् समिहेति सम् इधा अग्निम् दुवस्यत दुवस्यत घृतैः अतीचिमित्यतीचिम् आस्मिन् अस्मिन् हव्या हव्या जुहोतन जुहोतनेति जुहोतन सुसमिद्धाय शोचिषे सुसमिद्धायेति सुसमिद्धाय शोचिषे घृतम् घृतम् तीव्रम् तीव्रम् जुहोतन जुहोतनेति जुहोतन अग्नये जातवे एदसे जातवे जात वेदसे तंपा त्वा समिद्भिः समिद्भिरङ्गिरः समिद्भिरिति समिद्भिः अङ्गिरो घृतेन घृतेन वर्धयामसि वर्धयामसीति वर्धयामसि बृहच्छोचा शोचा यविष्ठा यविष्ठेति यविष्ठा उपत्वा त्वाग्ने अग्ने हविष्मदीः विष्मादीयघृताजीः घृताजीर्यन्तु यन्तु हर्यता हर्यतेति हर्यता जुषस्व समिधाः समिधो मम समिध इति संविधाः ममेति मम
भूर्भुवः भुवस्वाः सद्यौरीव द्यौरीव भूम्ना द्यौरिवेति द्यौः इव भूम्ना भूमिरिव भूमिरिव परिम्ना भूमिरिवेति भूमिः इव परिम्नेति परिम्ना तस्यास्ते ते पृथिवी पृथिवीदेव यजनी देव यजनी पृष्ठे देव यजनीति देव यजनी पृष्ठेऽग्निम् अग्निमन्नादम् अन्नादमन्नाद्याय अन्नादमित्यन्न अदम् अन्नाद्यायादधे अन्नाद्यायेत्यन्न अद्याय आदधे दधैति दधे आयम् अयम् गौः गौ कृष्णीः कृष्णीरक्रमीर् अक्रमीरसदति असदम् मातरम् पुरः पुरैति पुरः पितरम् च च प्रयन् प्रयन् स्वाहा प्रयन्निति प्रयन् स्वरिति स्वाहा अन्तश्चरति अन्तरित्यन्तः चरति रोचना रोचनास्य अस्य प्राणात् प्राणादपानति अपानतीत्यप अनति यक्षति अक्षन्महिषः किशोदिवम् दिवमिति दिवम् क्रीम् सद्धाम राममीराजति राजति वाक् वाक् पतङ्गाय पतङ्गाय धीयते धीयत इति धीयते प्रतिवस्तोः वस्तोरः अहद्युभिः युभिर्विद्युभिः अग्निज्योतिषन्ता अग्निज्योतिषमित्यग्नि ज्योतिषम् वायुमदीयम् वायुमदीयम् प्राणवादीयम् वायुमदीमिति वायुमदीयम् प्राणवादीयज्ञस्वर्ग्याम् प्राणवादीमिति प्राणवादीयम् स्वर्ग्याज्ञस्वर्गाय स्वर्ग्यामिति स्वाहाग्याम् स्वर्गायोप स्वर्गायेति स्वाहाग्याय उपदधामि दधामि भास्वादीयम् भास्वादीमग्निः अग्निर्ज्योतिः ज्योतिर्ज्योतिः ज्योतिरग्निः अग्निस्वाहा स्वाहा सूर्यज्योतिषम् सूर्यज्योतिषम् ता सूर्यज्योतिषमिति सूर्य ज्योतिषम् ता वायुमदीयम् वायुमदीयम् प्राणवदीयम् वायुमतीमिति वायुमदीयम् प्राणवादीयज्ञस्वर्ग्याम् प्राणवादीमिति प्राणवादीयम् स्वर्ग्यामज्ञस्वर्गाय स्वर्ग्यामिति स्वाहाग्याम् स्वर्गायोप स्वर्गायेति स्वाहाग्याय उपादधामि दधामि भास्वतीम् भास्वतीम् सूर्याः सूर्योज्योतिः ज्योतिर्ज्योतिः ज्योतिःसूर्याः सूर्यस्वाहा स्वाहा सजोः सजोर्देवेन सजोरिति सजोः देवेन सवित्रा सवित्रा सजोः सजोरात्याः सजोरिति सजोः रात्येन्द्रवत्या इन्द्रवत्यायुषाणः इन्द्रवत्येतीन्द्रवत्या युषाणो अग्निः अग्निर्वेतु वेतु स्वाहा स्वाहा सजोः सजोर्देवेन सजोरिति सजोः देवेन सवित्रा सवित्रा सजोः सजोरुषसा सजोरिति सजोः उषसेन्द्रवत्या इन्द्रवत्यादुषाणः इन्द्रवत्येतीन्द्रवत्या युषाणः सूर्याः सूर्यो वेतु वेतु स्वाहा स्वाहेह इह पुष्टिम् पुष्टिम् पुष्टिपतिः पुष्टिपतिर्दधातु पुष्टिपतिरिति पुष्टिपतिः तदा इह इह प्रजाम् प्रजाज्ञरामयतु प्रजामिति प्रा
प्रजापतिरग्नये प्रजापतिरिति प्रजापतिः अग्नये गृहपातये गृहपातयेरयिमते गृहपातय इति गृहपातये रयिमते पुष्टीपतये रयिमत इति रयिमते पुष्टीपतये स्वाहा पुष्टीपतय इति पुष्टीपतये स्वाहाग्नये अग्नयेन्नादाय अन्नादायान्नपतये अन्नादायेत्यन्न अदाय अन्नापतये स्वाहा अन्नापतये इत्यन्न पतये स्वाहा न मित्रम् अवनमित्रम् मे पश्चान्मेत्रम् अनमित्रम् पुरः पुरस्कृधि कृधीति कृधि इन्द्रः पश्चात् पश्चान्द्राः इन्द्रः पुरस्तात् पुरस्तादिन्द्राः इन्द्रो अस्मान् अस्माम् अभि अभिपातु पातु विश्वताः विश्वत इति विश्वताः इन्द्रो जिघाग्नेशताम् मनाग्नेसि मनाग्नेसि विशोचीनाः विशोचीनामि यस्य तात् तस्य तादित्यस्य तात् समिदसि समिदिति सम् इद् असि समिद्धः समिद्धो मे समिद्ध इति सम् इद्धः मे अग्ने अग्ने दीः देवी समेद्धा समेद्धा दे समेद्धेति सं हेद्धा हे अग्ने अग्ने दीयत्यासं दीयत्यासमिति दीयत्यासम् उपप्रयन्तो अध्वरम् उपप्रयन्त इत्युपप्रयन्ताः अध्वरम् मन्त्रम् मन्त्रम् वोचे वा वोचे वाग्नये अग्नये अग्नये आरे अस्मे अस्मे च अस्मे इत्यस्मे च शृण्वते शृण्वत इति शृण्वते अग्निर्मूर्धा मूर्धा दिवः दिवः कपुत् कपुत्पतिः पतिपृथिव्याः पृथिव्या अयम् अयमित्ययम् अपाग्नेरेताग्नसि रेताग्नसि जिन्वति जिन्वतीति जिन्वति उभावाम् आमिन्द्राग्नि इन्द्राग्नि आहुवद्धैः इन्द्राग्नि इति इन्द्राग्नि आहुवद्या उभा आहुवद्या इत्या उवद्यैः उभारादसः पादसः सः मादयद्धैः मादयद्या इति मादयद्धैः उभादातारौ दातारायुषाम् युषाग्निरयीणाम् अयीणामुभा उभा वाजस्य वाजस्य सातये सातये भुवे भुवे वाम् वामिति वाम् अयम् ते योनिः योनिर्वृत्तिजाः वृत्तियोजताः यतो जातः जातो अरोचथाः अरोचथा इत्यरोचथाः सञ्जानन् जानन्नग्ने अग्न आरोह आरोह रोहाथ अथानः मोवर्धया वर्धया रयिम् रयिमिति रयिम् अयमिह इह प्रथमः प्रथमोधायि धायि धातृभिः धातृभिर्होतार धातृभिर्वि धातृभिः होता यजिष्ठः यजिष्ठो अध्वरेषु अध्वरेष्वीत्याः ईत्यनिदीत्याः यमप्लावानः अप्लावानो मृगावः मृगावो विरुचुः विरुचुर्वनेषु विरुचुरिति विरुचुः वनेषु चित्रम् चित्रम् विध्वम् विध्वम् विषे विषे विध्वमिति विध्वम्
विशे वीश इति विशे वीशे अस्य प्रत्नाम् प्रत्नामम् अनुद्युतम् द्युताम् शुक्रम् शुक्रम् दोदुक्रे दोदुक्रे अक्रायः अक्राय इत्यक्रायः वयः सहस्रसाम् सहस्रसामृषिम् सहस्रसामिति सहस्रसाम् ऋषिमित्रिषिम् तनुपा अग्ने तनुपा इति तनुपा अग्नेऽसि असि तन्वन् तन्वन् मे मे पाहि पाह्यायुक्ताः आयुक्ता अग्ने आयुक्ता नित्यायुक्ताः अग्नेऽसि अस्यायुः आयुन्मे मे देहि देहि वच्चोदाः वच्चोदा अग्ने वच्चोदा इति वच्चः ताः अग्नेऽसि असि वच्चाः वच्चो मे मे देहि देह्यग्ने अग्ने यत् यन्मे मे तन्वाः तन्वाः ऊनम् ऊनम् तत् तन्मे महाप्रेणा आप्रेणा प्रेन्द्रानाः इन्द्रानास्त्वा त्वा शतम् शतामिमानाः इमानद्युमन्तम् दिमन्तांसम् दिमन्तमिदिद्युमन्तम् समी धीमहि धीमहि वयस्वन्तः वयस्वन्तो वयस्कृतम् वयस्कृताम् सहस्वन्तः वयः कृतमिति वयः कृतम् सहस्वन्तः सहस्कृतम् सहस्कृतमग्नेः सह कृतमिति सह कृतम् अग्नेः सपत्नदम्भानम् सपत्नदम्भानमदद्भासः सपत्नदम्भानमिति सपत्नदम्भानम् अदद्भासो अदाभ्यम् अदाभ्यम् चित्रावसो चित्रावसो स्वस्ति चित्रावसो इति चित्रावसो स्वस्ति ते ते पारम् पारमासीय असीयसम् सन्त्वम् त्वमग्ने अग्ने सूर्यस्य सूर्यस्य वच्चसा वच्चसा गथाः अगथा ऋषीणाम् ऋषीणाग्स्तुतेन स्तुतेन प्रियेण प्रियेण दाम्नाः दाम्नाहम् अहमायुषा आयुषा वच्चसा वच्चसा प्रजया प्रजया रायः प्रजयेति प्रजया रायस्कोषेण कोषेण ग्षीया ग्षीयाम्भः अम्भस्था स्थाम्भः अन्धोवः गो वक्षीय वक्षीयमहः महस्था स्तमः महोवः गो वक्षीय वक्षीयोर्जः ओर्जस्था स्थोर्जम् ओर्जम् वः गो वक्षीय वक्षीयरायः कायस्कोषाः कोषस्था स्थनायः कायस्कोषम् कोषम् वः गो वक्षीय वक्षीयरेवादीः रेवादीरमध्वम् त्वमध्वमस्मिन् अस्मिन् योनौ योनौ गोष्ठे गोष्ठे क्षये असि विश्वरूपी विश्वरूप्योर्जा विश्वरूपीति विश्वरूपी ऊर्जा मावीश आवीश विश गोपत्येन गोपत्येनेति गोपत्येन उपत्